ज्ञानानन्दमयं देवं निर्मलास्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। सर्वेभ्यो नमो नमः। मम नाम पूजिता सिंहाद्रि। अहं राजीवगान्धी परिसरे शिक्षाशास्त्री द्वितीयवर्षं पठन्ती अस्मि। अस्माकं विश्वविद्यालये प्रायोगिकशिक्षासन्दर्भे छात्रान् आम्रवाटिकां प्रति नीतवन्तः। तत्र 15 निमेषान् यावत् अस्मान् वृक्षेभ्यः साकं सम्भाषणं कर्तुं सूचितवन्तः। तत्र मम अनुभवः कथमस्ति इत्यस्मिन् विषये किञ्चित् वच्मि। पर्यावरणम् अस्माकं जीवनस्य अत्यन्तं महत्त्वपूर्ण अङ्गम् अस्ति। यत्किमपि वस्तु अस्मान् पर्यवेष्टयति, यत् अस्माकं जीवनं सम्भवयति, तत्सर्वं पर्यावरणस्य अन्तर्गतं भवति। वायुः, जलं, भूमिः, वनानि, जन्तवः, वृक्षाश्च पर्यावरणस्य अवयवाः सन्ति। यदि पर्यावरणस्य रक्षणं न कुर्मः तर्हि मानवानां जीवनं सङ्कटे स्थाप्यते। अतः अस्माभिः वृक्षारोपणं कर्तव्यं, जलरक्षणं च आवश्यकम्। स्वच्छं पर्यावरणं स्वस्थं जीवनं च यथार्थतया सहचरे भवतः। अतः वयं सर्वे पर्यावरणस्य संरक्षणार्थं सिद्धाः भवेम। तत्र मम अनुभवः इत्थं वर्तते। दीर्घतरवः, पक्षीणां शब्दाः, पृथिव्याः गन्धः, एतत् सर्वं दृष्ट्वा महदानन्दम् अनुभूतवती। प्रकृतेः परिवेशे स्थित्वा गाढं शान्तिम् अनुभूतवती। पत्राणां मन्दस्पन्दनं श्रुत्वा मानसिकविश्रान्तिः अनुभूतवती। अतः एवम् उच्यते, सिट्टिंग under a tree, the mind finds a lost calmness. 3 ways listening to nature could benefit for busy students. First one, boost restful sleep. Nature sounds build the rest digest response, helping the body and mind drift to sleep. Second one, improve health. Stress reduction impacts health and can aid in increasing immune system activity. Third one, improve well-being. Nature sounds could reduce depression symptoms by lessening levels of stress and external noise that the world is surrounded by. प्रकृति संसाधनं नास्ति, सा जीवनशक्तिः। प्रकृति विना न जलं, न वायुः, न अन्नं, न जीवनम्। मानवकर्मणां, वनस्पतीनां, पशूनां, प्राकृतिकवासव्यवस्थानां च उपरि प्रभावः अधिकमस्ति। वृक्षछेदनं केवलं नद्याः, भूमेः, पशूनां, पक्षीणां च कृते एव हानिः नास्ति, अस्माकं कृते अपि हानिः भविष्यति। वयमपि पर्यावरणे एकः अङ्गः वर्तते। प्राकृतिकसंसाधनानाम् इत्युक्ते जलं, भूगर्भरसायनानां, वनानां च अधिक उपयोगं कृत्वा अग्रिमतराणां कृते किं यच्छामः इत्यादि विषयाणाम् उपरि मम चिन्तनम् आसीत्। जलं, विद्युच्छक्तिः, इन्धनं च अल्पम् उपयुज्य प्राकृतिकसंसाधनानां संरक्षणम्। प्लास्टिक् स्थाने वस्त्रस्यूतानि एवम् आर्गानिक् खाद्यपदार्थं च ग्रहणम्। वृक्षारोपणम्, उद्यानपालनं च, हरितप्रदेशांश्च रक्षणं कर्तव्यम्। स्वच्छतायाः अभियानेषु, जागरूकतायाः कार्यक्रमेषु च सहभागिता, तदा प्रकृतिरक्षणसम्बन्धनीतिषु समर्थनं च कर्तव्यम् इति सङ्कल्पितवती। Family gardens, where memories and vegetables grow together.